नाम हरिणीं सुवर्णरजसार्जनां चन्द्रां हिरण्मयी लक्ष्मी जातवेदं ताम् आवाजातवेदो लक्ष्मीमन्पगामिनीं तस्यां विन्देयं गामसुसूसनाम् अश्वपूर्वरथमध्यं हस्तिनादप्रमोदिनीं श्रीं देवीमुपमहये श्रीमादेवी जुषदां कंसोस्मितं हरिणीं ज्वलन्ति तपां त्रपन्तीं पद्मेस्तं पदं वर्णातामिमो भये श्री चन्द्रां प्रवंश यस्य ज्वलन्तीं श्री लोकदेवा जुष्टामुदारं तां पद्मिनीं शरणं प्रपद्ये आलक्ष्मीमेन शन्तं त्वणे वर्णे तं सोऽधिजीवातो वनस्पतिषु रक्षत्वो बिल्वः तस्य फलानि तीपसा नुदन्ति लक्ष्मी उपेतुमादेशिक्षका कीर्तिशा मलिना सा प्रादोभूतमिश्रन् राष्ट्रिस्मिन् कीर्तिमुदि ददातु मे श्रुपिपासामलं ज्येष्ठा लक्ष्मी नाश्यायम् आभूति निपुणमे गुहा गन्धद्वारा दुर्दशा दृष्टपुष्टं करिष्यणीम् ईश्वरीं सर्वभूतानां तामिहोपये श्रियं मनसा काममुक्तिं वाचिं मयि पशूनां रूपमन्यस्य मयि श्रेयतं यशा कर्दमेन प्रजाभूता मयि सम्भव कर्दनं श्रीं वासाय मे कुले मान्तरं पद्मालिने आपं सृजन्तु सिद्धानि चिक्कलितवस्मे गृहे चीनादेवी मातरं श्रेयवासै मे कुले आद्रा पुष्करणे पौष्टे पिङ्गालां पदमलिनी चन्द्रां हिरण्मयी लक्ष्मी जातवेदो महावहा आद्रायां करणीं यष्टिं सुवर्णा हेममालिनीं सूर्यं हिरण्मयी लक्ष्मी जातवेदो महावहा ताम् आवाजातवेदो लक्ष्मीमन्पगामिनीं तस्यां हिरण्ये प्रभूतं गावो दस्यु या शुचि प्रयुक्त भूत्वा जुआदाज्यं वहा सूक्तं पञ्चदशा च श्रीकामं सन्तत जपे हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यविन्देयं गावस्वं पुरुषाणाम् अस्य पूर्वा प्रथमध्याम् हस्तिनादप्रमोदिनीं श्रियं देवीमुपमहये श्रीमादेवी जुषदां कांसोऽस्मिरण्यप्राकारं ज्वलन्तीं त्रयन्ततीं तर्पयन्तीं चां पद्मवर्णां तामिहोपमहये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीमेन शतां तां ऋणे आदित्यवर्णे तपसोऽधियातो वनस्पतिस्तवृक्षोदबिल्वः तस्य फलानि तपसानि दन्तु मायान्तरायस्य बाह्या अलक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिवासः भूतस्मि राष्ट्रस्मिन् कीर्तिमिद्धिं ददातु मे श्रीश्चां गन्धाद्वारा दुरादशां पुष्टिं श्रीणीं ईश्वरीं सर्वभूतानां तामिहोपश्रियं मनसः काममाकोतिं वाचा सत्यमसीमयि पशूना गुरुवमन्नस्यां श्री श्रीशयतां यशः प्रजाभूता मयि संवर्धना श्रियं वायस मे कुले मातरं पद्ममालिनीं आपः श्रेयन्तु सिद्धानि चकली वसमे गृहे देवी मातरं श्रियं वास मे कुले पुष्टिं पिङ्गलं पङ्गमालिनीं चन्द्रां लक्ष्मीं जातवेदो महावः सवर्णां सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं तस्यां हिरण्यं प्रभूतं गावो दास्यो स्वानं विदेयं पुरुषाणां यः शुचिप्रवृतो भूत्वा जुयुदाजिन्मयं च श्रीकामस्य सततं जपेत् हरिणीं सुवर्णरजतां चन्द्रां मे लक्ष्मी जातवेदो वः त्वामुवाजातवेदो लक्ष्मीमन्पगामिनीं यशामिरण्ये विन्देऽहं गामस्या पुरुषानः अश्वपूर्वा रत्नमध्ये हस्तनाद प्रमोदिनी श्रियं देवीमुपमहये श्रीमा देवी जुषदां कासमुते हिरण्ये प्रक्रामब्ध ज्वलन्ति तयन्ति पद्मस्था पद्मवर्णा तामिहोपमहये श्रियं चन्द्राप्रभासा यशलन्तीं श्रियं लोके देवदुष्टामुदारां
तं पत्नीमि शरणं प्रपद्ये आलक्ष्मीन तं मुने आदित्यवर्णे तु सप्तो जातो वनस्पते वृक्षो बिल्वः तस्यापलादि निष्पत्नुतुं व्यप्रलक्ष्मी उपेतु मा देव सखा कीर्तिश्च मनीषाः पादोस्त्रभूता सृष्टिं कीर्तिं मे ददातु मे सुक्ष प्रदा मलादेश्च महालक्ष्मी रहस्यहम्य आभूति समृद्धि च सर्णां निर्मे ग्रहे गन्धद्वारा दुरादष्टा निष्ठपुष्टे करिष्णीम् ईश्वरे सर्वभूतानां तामिहो महेश्वरे मनसा कामा पृथ्वीवा च सत्यमासीमहे पशूनां रूपमन्नस्य महेश्वरे श्रेतं यथा कर्दमेन प्रजाभूता मये सम्भव कर्दम श्रियं वासमे कुले मातरं पदमालिनी कपातु जन्तु चिक्लानि चिक्लित वासमे गृहे नीच देवी मातरं श्रियं वासमे कुले आद्रा पुष्करणी पुष्टे पिंगला पदमालिनी चंद्रा हिरण्यमल्लक्ष्मी जातवेदो महावः आद्राया कर्णी अष्टे सुवर्णा हेममालिनी सूर्या हिरण्यमल्लक्ष्मी जातवेदो वः सामवा जातवेदो लक्ष्मी मनपगामिनीं यस्यामिरण्ये प्रवतो गावच्चो सविन्दे स पुरुषानः या सुजे प्रयुतो भूता विवेद्यं सूक्तं प्रथम श्री काम सप्तम जपेत् हरिणीं सुवर्णरस्तस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनादं प्रमोदिनीं श्रियं देवीमुपह्वये श्रीमान् देवी जुषदां कां सोऽस्मितां हिरण्यप्राकारं मातरं ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये आलक्ष्मीर्मेण सुतां ताम्रणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तववृक्षोतबिल्वः तस्य बलानि तपसा तुनन्तु माय्यन्तरयश्च बाह्या लक्ष्मीः अवेतु मां देवसखः कीर्तिश्च मणिनासः पादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवेद्यं ददातु मे शुप्तिपाशां मलां दृष्टामलक्ष्मी नास्याम्यः आभूतिमस्मृद्धिं च सर्वां निरुद्ध मे करात् गन्धद्वारं दुरादर्शां नित्यपुष्टां करिष्णीम् ईश्वरीं सर्वभूतानां तामिह पह्वयस्यां मनसः काममापूतिं वाचा सत्यमसीमहे पशूनां रूपमन्यस्य मयि शेषयताम्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले गोत्रं पद्ममालिनीम् आप्रासृजन्तु स्निग्धानि चिक्लितवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणे पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम्रकर्णीं यष्टीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यप्रभूतं गावो दास्यो स्वं विन्देयं पुरुषाणां यः श्रुतिप्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् हिरण्यवर्णां हरिणीं सुवर्णजस्त्रया चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो ममावः तामावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यविन्देयं ग्रामस्वं पुरुषाणाम् अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीं पह्वये श्रीमादेवी जुषतां कां सोऽस्मितां हिरण्यप्राकारां मातरां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो पह्वये श्रियं चन्द्रां प्रभासां यशसां जलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेण शुतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्वं वृक्षोतबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिपाशामलां ज्येष्ठामलक्ष्मीनाशयाम्यः अभूतिमसमृद्धिं च सर्वानिर्णुतु मे गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणि ईश्वरीं सर्वभूतानां तामिहो पह्वये श्रियं
मनसः काममाकोतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रियश्रियतान्यसा कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्मवादिनी आपः श्रियन्ति स्निग्धानि चिक्लितवशमे ग्रहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आद्रां यः करणीं यष्टिं स्वर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्दुतं गावो दास्यो स्वामिन्देयं पुरुषानः यः शुचिप्रयतो भूत्वा जुह्यादार्जमन्वः शुक्तं पञ्चदशं च श्रीकामः सततं जपेत् सुवर्णरत्नस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः काम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वपुरवामृतमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां माध्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे न श्रुतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तराय्याशबाह्या लक्ष्मी उपैतु मां देवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेर्धिं ददातु मे शुक्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णोति मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकोतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं आपाश्रिजन्तु स्निग्धानि चिकलितवसमे ग्रहे हे मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वां विन्देयं पुरुषानहं यः शुचे प्रयतो भूत्वा जुहूयादाज्यमन्वहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् नवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां मृण्मयी लक्ष्मी जातवेदो मावः कामहाव जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्सां पुरुषाणाम् अस्तपूर्वामृतमध्याम् हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपह्वये श्रियं चन्द्रां प्रभासां यस्सा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये आलक्ष्मी मे सुतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवरच्योत बिल्वा तस्य फलानि तपसानुदन्तो मायान्तरायांश बाह्या लक्ष्मी उपेतु मां देवसखा कीर्तिस्सा मणिना सह राधो भूतोऽसि राष्ट्रेऽस्मिन् कीर्तिमिर्धिं ददातु मे श्रुतिपासामलां ज्येष्ठामलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्मे ग्रह गन्धद्वारां दुरादर्शा नित्यपुष्टां गणेश्वरे ईश्वरे सर्वभूतानां तामिहोपह्वये श्रियं जन्नाकाममाकोतिं वाचा सत्यमसीमहि पशूनारूपमन्यश्च मयि श्रेता कर्दमेन वृद्धाभूता मयि सम्भव कर्दमा श्रियं वासने कुले मातरं पद्मालिनी आवासयन्तु शिखदाने चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासमे कुले आद्रां पुष्करणे पुष्टिं पिङ्गलां पद्मालिनी चन्द्रां हिरण्मयी लक्ष्मी जातवेदो मावः आद्रां यः कर्णे यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयी लक्ष्मी जातवेदो मावः तामहाव जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यप्रभूतं गावो दासोऽस्यान् विन्देयं पुरुषाणां यास्तुते प्रयतो भुक्ता जुह्यादाज्बन्धुः सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्
वर्णीं सुवर्णरथस्त्वयां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनुभगामिनीं यस्यामिरण्यमिन्देयं गामश्वं पुरुषानः अस्य पूर्वामृतमध्यामस्तिनादप्रमोदिने श्रियं देवीमुपह्वये शिर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारा मातरां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां शरणं प्रपद्ये अलक्ष्मीर्मेण सतां ताम्रणे आदित्यवर्णे तपसो धियातो वनस्पतिस्तव दीक्ष्योत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे क्षत्रिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीम् ईश्वरीं सर्वभूतान् तामिहोपह्वयेष्यं मनसः काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य महिषे श्वेताम्यजः कर्दमेन प्रजाभूता महिषं भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्थितं सुनिग्धाने चिकले तव समे गृहे हितदेवीं मातरं शिवं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनुभगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देयं पुरुषानः यः सुते प्रयतो भूत्वा जूयादाज्मन्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। अरे मारे भाई फोन तामावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानः काशपूर्वां रथमध्यां हस्तिनाथ प्रमोदिनी श्रियं देवीमुपह्वये श्रीमादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां मातां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो माह्यान्तरायश्च बाह्या लक्ष्मीः उभयतु मां देवसखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षोत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाणि निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणि ईश्वरीं सर्वभूतानां तामिहोपह्वयेष्य मनसः काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीशयतां यथा कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपः सृजन्तु स्निग्धानि चिक्ली तव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्योऽस्वान् विन्देयं पुरुषानः यस्तुते प्रयतो भूत्वा जूयादाज्जमन्वः सूक्तां पञ्चदशर्चं च श्रीकामः सततं जपेत्। सुवर्णरजतस्त्वजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानः अश्वपूर्वां रत्नमध्यां हस्तिनाथ प्रमोदिनीं श्रियं देवीमुपह्वये शिर्मादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां मातरां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां
तां पद्मिनीमिं शरणहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सुप्तिपासां बलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाणि रुद्ध मे गृहात् गन्धद्वारा दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाच सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीशरीरतां सह कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रे जन्तु सिग्धानि चिकिलितवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यास्यां हिरण्यप्रभूतां गावो दास्योऽस्मान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये शिर्मादेवी जुषतां कां सोऽस्मितां हिरण्यप्राकारां मातरां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदारां तां पद्मिनीमिं शरणहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सुप्तिपासां बलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् वृद्धिं च सर्वाणि रुद्ध मे गृहात् गन्धद्वारा दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाच सत्यमसीमहीं पशूनां रूपमन्यस्य श्रीश्रियतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रे जन्तुसिग्धानि चिकिलितवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानहम् असपूर्वां रथमध्यां हस्तिनादप्रमोदिनी श्रियं देवीमुपह्वये श्रीमादेवी जुषतां कां सोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु माह्यान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यन्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं
मनसा काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीशयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपासृजन्तु स्निग्धाने चिक्ले तव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्योस्वान् विन्देयं पुरुषाणां या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् वर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्देयं गामश्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये शीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्यः अलक्ष्मीः उपैतु मां देवसगः कीर्तिश्च मणिना सह राजुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे क्षत्तिपासामलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्दुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीम् ईश्वरीं सर्वभूतानां तामियोपह्वये श्रियं मनसः काममाकोतिं वाचः सत्यमसीमये पशूनां रूपमन्नस्य मयि शेषयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः सजन्तु स्निग्धानि चिक्ले तव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आदां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विन्देयं पुरुषानः यः सुते प्रयतो भूत्वा जुहुयादाज्यवन्मः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् हिरण्यवर्णां हरणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीलक्ष्मीं जातवेदो मावः तामहावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यरूपं वामस्वां पुरुषानः हस्तपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमादेवी जुषतां कां सोऽस्मितं हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्ते श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये लक्ष्मीं सतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायं स बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह राधो भूतोऽस्य राष्ट्रेऽस्मिन् कीर्तिमिर्दिं दातु मे क्षुत्तिपासामलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अभूतिं समृद्धिं च सर्वान्नत मे गृह गन्धद्वारं दुरादर्शा नित्यपुष्टां गणेशरे ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसा काममाकोतिं वाचा सत्यमसीमहे पशूनारूपमन्यश्च मयि श्रितजुषः कर्दमेन प्रजाभूता मयि सम्भव कर्दमः श्रियं वास्य मे कुले मातरं मद्मालिनीम् अंगाशतुयानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वास्य मे कुले
आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामणिलक्ष्मी जातवेदो मावः आद्रां यःकर्णी यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो मावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देयं पुरुषानः या श्रुति प्रयतो भुक्ता जुह्याता च वन्दता सूक्तां पञ्चदशं तं च श्रीकामः सततं जपे हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वपुरवां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपव्वये शिरमा देवी जसतां कांसोऽस्मितां हिरण्यप्राकारां माध्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपव्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण स्थितां तां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेर्धिं ददातु मे शुक्तिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपव्वये श्रियं मनसः काममाकोतिं वाचः सत्यमशीमयीं पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकिलितवसमे गृहे निजदेवे मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्योऽस्मान् विन्देयं पुरुषानः यः श्रुते प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं यस्यैवेमुपव्वये श्रीमान् देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां माधरां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपव्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण सदां तां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानः अश्वपूर्वां रथमध्यां प्रबोधिनीं श्रियं देवीमुपव्वये श्रीमान् देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां मातरं ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपव्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां तां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलानि तपसा गृह्णन्तु मायान्तरायश्च बाह्या लक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेर्धिं ददातु मे शुक्तिपासामलां ज्येष्ठामलक्ष्मीं नाश्रयाम्यहम् आभूतिं समृद्धिं च सर्वान् निरुद्ध मे गृहात् गन्धद्वारां दुरादश्चां नित्यपुष्टां करिष्ये ईश्वरीं सर्वभूतानां तामिहोपव्वये श्रियं मनसा काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम
श्रियं वासय मे कुले मातरं पद्ममालिनीम् आभास्य जन्तु स्निग्धानि चिकलिद्वसमे गृहे नीतदेवीं मातरं श्रियं वासय मे कुले आजां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणां यासुदे प्रयतो भूत्वा दुर्यादाशुवन्वः सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्वर्णां हरिणीं सुवर्णरस्तजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणाम् अश्वपूर्वामृतमध्याम् अस्तिनाद प्रमोदिनीं श्रियं देवीमुपभये श्रीमां देवी जितताम् कांसोस्मितां हिरण्यप्राकारं मातां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभयस्यां चन्द्रां प्रवासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदाराम् तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां कामिने आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तविच्छोदविल्वः तस्य फलानि तपसा जनन्तु मायान्तरायश्च बाह्यालक्ष्मीम् उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे शुक्तिपाशामलान्येष्टामलक्ष्मीं नाशयाम्यः आभूतिमस्मृद्धिं च सर्वां निरुद्ध मे ग्रहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपभयस्यां मनसा काममाकूतिं वाचा सत्यमसेमयीं वसूनां रूपमन्यस्य मयि श्रीश्वेतानि सा कर्दमेन प्रजा भूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आभासयन्तु स्निग्धानि चिकिलिद्वसमे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महादाज्यवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणां यासुते प्रयतो भूत्वा जूयादाज्यवन्वां सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषाणः हस्तपूर्वामृतमध्यां हस्तिनाद प्रमोदिनीं श्रियं देवीमुपभये श्रीमादेवी जुषताम् तां सोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण स्थितां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोदविल्वः तस्य फलानि तपसा ददन्तो मायान्तरायश्च बाह्यालक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्य राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे श्रुतिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्येतत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपभयस्याम् मनसा काममाकूतिं वाचा सत्यमसीमहे पशूनां रूपमन्यस्य महिषेश्वरितामिता कर्दमेन प्रजा भूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपाश्रियन्तु सिग्धानि चिक्लीदवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो
वेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानः यस्तुते प्रेतो भूत्वा जुह्यादाच्यमन्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं स्वर्णरजतां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यविन्देयं रामस्वं पुरुषानहम् अश्वपूर्वाव्रतमध्यामस्तिनाद प्रमोदिनीं श्रियं देवीमुपवये श्रीमादेवी सुसुतां तां स्वस्मितां हिरण्यप्राकारां मातरं ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेण सुतां तामेणे आदित्यवर्णे तपसोऽधियातो वनस्पतिस्तवलिक्षोतबिल्वः तस्य फलानि तपसा ददन्तु मायान्तरायश्च बाह्या लक्ष्मीः उभयतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे शुक्तिमासां फलादेष्टामलक्ष्मीर्नास्याम्याम् अभूतिमसमृद्धिं च सर्वां निरुद्धमेघात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यिणीम् ईश्वरीं सर्वभूतानां कामेहोपभयेष्यां मनसा काममापूर्तिं वाचा सत्यमसेमहे पशूनां रूपमन्यस्य महेश्वरशयतां यथा कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासमे कुले मातरं पद्ममालिनीम् आपासयन्तु स्निग्धानि चित्रिवसमे गये निजदेवी मातरं श्रियं वासमे कुले आद्रां पुष्पणे मूर्ते विमलां पद्ममालिनीं चन्द्राहिरण्मयी लक्ष्मीं जातवेदो महावः आद्राय कर्णीव्यष्टिं सुवर्णा हेममालिनी सूर्याहिरण्मयी लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यप्रभुतो गावो दास्योऽस्वान् विन्देयं पुरुषानहम् यस्तुते प्रेतो भूत्वा जुह्यादाच्यमन्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानः अश्वपूर्वाव्रतमध्याम् अस्तिनाद प्रमोदिनीं श्रियं देवीमुपवये श्रीमादेवी सुसुतां कां स्वस्मितां हिरण्यप्राकारां मातां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेण सुरान्वामृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तववृक्षोतबिल्वः तस्य फलानि तपसा ददन्तु मायान्तरायश्च बाह्या लक्ष्मीः उभयतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे श्रुतिमासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्धमेग्रहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेषणीम् ईश्वरीं सर्वभूतानां तामेहोपवये श्रियं मनसा काममाकोतिं वाचा सत्यमसीमहे पशूनां रूपमन्यश्च महेश्वरशयतां यथा कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपासयन्तु स्निग्धानि चिक्लीकवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः कर्णिर्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानः यस्तुते प्रेतो भूत्वा जुह्यादाच्यमन्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं स्वर्णरजतां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं रामस्वं पुरुषानहम् अश्वपूर्वाव्रतमध्याम् अस्तिनाद प्रमोदिनीं श्रियं देवीमुपवये श्रीमादेवी सुसुतां कां स्वस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां
तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सतां ताम्रेणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिश्चोतविद्वाः तस्य बलानि तपसा ददन्तु मायान्तरायश्च बाह्या लक्ष्मीः उभयतु मां देव सखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्युं ददातु मे शुक्तिपासामलान्तेष्टामलक्ष्मीं नाशयाम्यहम् आभूतिमस्मृत्यं च सर्वान् निरुद्य मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां परिष्णीम् ईश्वरे सर्वभूतानां तामेवोपभयस्यां मनसा काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रेष्ठरामेव कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासमे कुले मातरं पद्ममालिनीम् आकाशयन्तु स्निग्धानि चिक्लितवसमे गये निजदेवीं मातरं श्रियं वासमे कुले आद्रां पुष्करणीं पुष्टे पिङ्गलां पद्ममालिनीं चन्द्राहिरण्मयी लक्ष्मीं जातवेदो मावा आद्राय कर्णीं यष्टीं सुवर्णाय मालिनीं सूर्याहिरण्मयी लक्ष्मीं जातवेदो मावा तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वां विन्देयं पुरुषाणां यासुते प्रयतो भूत्वा जूयादाज्यमन्वां सुक्तं पञ्चदशर्चं च श्रीकामस्ततं जपेत् हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्द्रेयं स्वामस्वं पुरुषानः अश्वपूर्वामृतमध्यामस्तिनादः प्रमोदिनीं श्रियं देवीं उपभये श्रीमादेवी सुसतां कांसोऽस्मितां हिरण्यप्राकारां मालां दुरन्तीं कृष्णां तर्पयन्तीं पद्मेष्ठां भगवर्णां स्वामियोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टां उदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोतविल्वः तस्य फलानि तपसा ददन्तु मायान्तरायश्च बाह्या लक्ष्मीः उभयतु मां देव सखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे श्रुतिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्मल मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेषणीम् ईश्वरीं सर्वभूतानां तामेवोपभयस्यां मनसा काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठरामेव कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपासयन्तु सिद्धानि चिक्लितवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आदां पुष्करणीं पुष्टे पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां कर्णीं यष्टीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानः यासुते प्रयतो भूत्वा जूयादाज्यमन्वः सूक्तं पञ्चदशर्चं च श्रीकामस्ततं जपेत् हिरण्यवर्णामरणीं स्वर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्द्रेयं गामस्वं पुरुषाणाम् अश्वपूर्वामृतमध्यामस्तिनादः प्रमोदिनीं श्रियं देवीं उपभये श्रीमादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां मातरं ज्वलन्तीं कृष्णां तर्पयन्तीं पद्मेष्ठां पद्मवर्णां तामेवोपभयस्यां चन्द्रां प्रभासां विश्राजुवन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सतां तामेणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोतविल्वः तस्य फलानि तपसा ददन्तु मायान्तरायश्च बाह्या लक्ष्मीः उभयतु मां देव सखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे श्रुतिपासामलां ज्येष्ठामलक्ष्मीं दास्याम्यहम् आभूतिमसमृद्धिं च सर्वान् निरुद्य मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्मीम् ईश्वरीं सर्वभूतानां तामेवोपभयस्यां मनसा काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठरामेव कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आवासयन्तु स्निग्धानि चिक्लितवसमे गये निजदेवीं मातरं श्रियं वासय मे कुले
आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रायः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो यदुदे प्रदो भूत्वा दिव्यादाज्यमन्वां सुक्तं पञ्चदशवर्षं च श्रीकामस्तुतं जपेत् ॐ हिरण्यवर्णां हरणीं सुवर्णरथस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विधेयं कामस्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनाथप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमादेवी सुसदां कां स्वस्मितां हिरण्यप्राकारां मातां दुरन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां विसदां दुरन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा रुदन्तो माह्यान्तरायश्च बाह्या लक्ष्मी उपैतुमां देवसखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमित्यं ददातु मे स्वस्तिपासामलां ज्येष्ठामलक्ष्मीनाथयाम्यहम् अभूयवसनसिद्धा सर्वाणि सदमे गृहात् ग्रन्थद्वारं दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामयोपह्वये श्रियं मनसः काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य महिषे सहितामिदा कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिने आपश्रियन्तु निगधाने चिक्ले तस्मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यःकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानः यस्तुजे प्रयतो भूत्वा जुयादास्यमन्वः सूक्तं पञ्चदशं च श्रीकामस्तुतं जपेत् ॐ हिरण्यवर्णां हरणीं सुवर्णां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विधेयं कामस्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनाथप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमादेवी सुसदां कां स्वस्मितां हिरण्यप्राकारां मातां दुरन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां विसदां दुरन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशितां तां ऋणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा रुदन्तो माह्यान्तरायश्च बाह्या लक्ष्मी उपैतुमां देवसखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमित्यं ददातु मे शुक्तिपादामलां ज्येष्ठामलक्ष्मीनाथयाम्यहम् अभूतिमुदीर्तिमुद्रां सर्वाणि गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य महिषे श्वेताम्यसः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आभाश्रियन्तु स्निग्धाने चिक्ले तस्मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यःकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वं विन्देयं पुरुषानहम् यस्तुजे प्रयतो भूत्वा जुयादाज्यमन्वां सूक्तं पञ्चदशं च श्रीकामस्तुतं जपेत् ॐ हिरण्यवर्णां हरणीं सुवर्णरथस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विधेयं कामस्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनाथप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमादेवी सुसदां कां स्वस्मितां हिरण्यप्राकारां मातां दुरन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं
चन्द्रां प्रभासां विश्राजनन्ते श्रियं लोके देवदृष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलसेमेन शतां साङ्गणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसान् लब्धो मायन्तरायश्च बाह्यालक्ष्मी उभयतु मां देवसखा कीर्तिश्चामणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्यं ददातु मे स्वस्तिवासामलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अबोधिमसविद्यं च सर्वाण्यर्तमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशणीम् ईश्वरीं सर्वभूतानां तामिरोपभये श्रियं मनसः काममाकोटिं वाचा सत्यमसेमहे पशूनां रूपमन्यस्य महेशे सदानुज कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपास्यन्तु सिद्धानि चिक्ले तव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आदां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आदां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामहावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दस्यु स्वान्निन्देयं पुरुषानः यस्ते प्रेतो भूत्वा जुयादाच्यमन्वः सुक्रं पञ्चदशर्चं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरत्नां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वामहावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विधेयं रामस्वं पुरुषानः अश्वपूर्वामृतमध्यामस्तिनाद प्रमोदिनी श्रियं देवी प्रपद्ये श्रीमान् देवी जुषतां कां स्वस्मितां हिरण्यप्राकारां नादं ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां कामिहोपभये श्रियं चन्द्रां प्रभासां निशना ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां दामिने आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तविच्छोतविवः तस्य फलानि तपसां गन्धो मायन्तरायश्च बाह्यालक्ष्मीम् उभयतु मां देवसखा कीर्तिश्चामणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्यं ददातु मे सुप्तिमासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् आभूतिमस्मृद्धिं च सर्वां निर्णमेकात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं मनसा काममाकोटिं वाचा सत्यमसेमये पशूनां रूपमन्यस्य मयि श्रीचेतानि सह कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपास्यन्तु स्निग्धानि चिक्लितवसमे गये निजदेवीं मातरं श्रियं वासय मे कुले आदां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रायाः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामहावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यु स्वं विन्देयं पुरुषानः यासुदे प्रेतो भूत्वा जुयादाच्यमन्वः सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामहावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यामस्तिनाद प्रमोदिनी श्रियं देवीमुपभये श्रीमादेवी जुषतां कां स्वस्मितां हिरण्यप्राकारां मातरं ज्वलन्तीं तृप्तां तर्पयन्तीं परमे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां विश्वाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां त्वां आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तो मायन्तरायश्च बाह्यालक्ष्मी उभयतु मां देवसखा कीर्तिश्चामणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अबोधिमसविद्यं च सर्वाण्यर्तमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं मनसः काममाकोटिं वाचा सत्यमसेमहे पशूनां रूपमन्यस्य मयि शेषदामित कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपास्यन्तु सिग्धानि चिक्ले तव समे गृहे निजदेवीं मातरं श्रियं
श्रियंवासे मे कुले आदां पुष्करणे पुष्टे पिंगलां पद्मालिने चंद्रामिरण्मयी लक्ष्मीं जातवेदो महावः आदां यः कर्णे यस्मिन् सुवर्णा हेममालिने सूर्यामिरण्मयी लक्ष्मीं जातवेदो महावः ताम आवः जातवेदो लक्ष्मीमनपगामिने यस्यामिरण्यं प्रभूतं गावो दस्युस्वं विद्येयं पुरुषानः यस्ते प्रेतो भूत्वा जोयादाच्यमण्वः सूक्तं पञ्चदशं च श्रीकामः सतं जपेत् ॐ हिरण्यवर्णां हरिणीं स्वर्णरजतां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यमिन्देयं रामस्वं पुरुषाणाम् अश्वपूर्वामृतमध्यामस्तिनाथप्रमोदिनीं श्रियं देवीं उपव्ये श्रीमां देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारां मातरां जलन्तीं तृप्तां तर्पयन्तीं पद्मेष्ठां पद्मवर्णां ताम्योपव्ये श्रियं चन्द्रां प्रभासां यशसा जलन्तीं श्रियं लोके देवदुष्टां तारां तां पद्मिनीं शरणं प्रपद्ये अलस्मिर्मेण स्थितां कालिने आदित्यवर्णे तपसो विजातो वनस्पतिस्तवरिच्योतबिल्वः तस्य फलानि तपसान्वन्तु मायान्तरायश्च बाह्यालक्ष्मीम् उभयतुमां देवसखा कीर्तिश्चामन्यासः प्रादुर्भूतोऽस्मिन् कीर्तिनित्यं ददातु मे शुक्तिमासां वरादेष्टामलक्ष्मीर्नाश्रयाम्यहम् अवसोचनसिद्धिं च सर्वां निरुद्धमेकः गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीम् ईश्वरे सर्वभूतानां तामिहोपभयस्यं मनसा कामाकोतिं वाचा सत्यमसीमये पशूनां रोगमन्यस्य महेश्वर्यतामेधा कर्दमेन प्रजाभूता महेशम्भवकर्दमात् श्रियं वासये कुले मातरं पद्मालिनीम् आपासयन्तु स्निग्धानि चिक्रीवसमेघे निजदेवी मातरं श्रियं वासये कुले आदां पुष्करणे पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रायः कर्णिल्यष्टिं सुवर्णा हेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्युस्वं विन्देयं पुरुषानः यस्तुते प्रेतो भूत्वा जूयादाच्यमन्वः सूक्तं पञ्चदशं च श्रीकामः सतं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यमिन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमध्यामस्तिनाथप्रमोदिनीं श्रियं देवीमुपव्ये श्रीमादेवी जुषतां कां सोऽस्मितां हिरण्यप्राकारां मातरं जलन्तीं तृप्तां तर्पयन्तीं पद्मेष्ठां पद्मवर्णां तामिहोपव्ये श्रियं चन्द्रां प्रभासां यशसा जलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलस्मिर्मेण स्थितां ताम्रे आदित्यवर्णे तपसो जातो वनस्पतिस्थलवृक्षोदबिल्वः तस्य फलानि तपसान्वन्तो मायान्तरायश्च बाह्याः लक्ष्मीः उभयतुमां देवसखा कीर्तिश्चामन्यासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिनित्यं ददातु मे स्वस्तिवासामलां ज्येष्ठामलक्ष्मीनाशयाम्यहम् अभूतिवसमृद्ध्यं च सर्वाण्यर्धनविग्रह गन्धद्वारां दुरादर्शां नित्यपुष्टां करेश्वरीं ये सर्वभूतानां स्वामिनोपव्ये श्रियम् मनसः काममाकोतिं वाचा सत्यमसीमहे पशूनां रूपमन्यस्य मयि श्रेष्ठहितामिष कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपाश्रयन्तु स्निग्धानि चिक्लीरवसमेघे निजदेवी मातरं श्रियं वासय मे कुले आदां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः आदां यः कर्णिल्यष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दस्युस्वं विन्देयं पुरुषानः यस्तुते प्रेतो भूत्वा जोयादाच्यमन्वः सूक्तं पञ्चदशं च श्रीकामः सतं जपेत् ॐ हिरण्यवर्णां हरिणीं स्वर्णरजतां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः
ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं विधेयं रामस्वं पुरुषाणाम् अश्वपूर्वामृतमध्यामस्तिनाद प्रमोदिनीं श्रियं देवीमुपभये श्रीमादेवी जुषतां कांसोस्मितां हिरण्यप्राकारां मातरं ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां विसुधा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारम् तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे सदां दामिने आदित्यवर्णे तपसो धियातो वनस्पतिस्तवरिक्षोदविवाह तस्य बलानि तपसा गृह्णन्तु मायान्तरायश्च बाह्यालक्ष्मीः उपैतु मां देवसखा कीर्तिश्चामन्यासा राजुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेत्यं ददातु मे शुक्तिपाशां बलाङ्गेष्टां लक्ष्मीं नाशयाम्यहम् अवरोधितमेत्यं च सर्वान्निर्गमेग्रा गन्धद्वारां दुराकर्षां नित्यपुष्टां करिष्ये ईश्वरे सर्वभूतानां तामिहोपभये श्रियं मनसा कामाकृतिं वाचा सत्यमसीमहे वसूनां रूपमन्यस्य मयि श्रेष्ठदायसा कर्तमेन प्रजाभूता मयि सम्भवकर्णना श्रियं वासे मे कुले मातरं पद्ममालिनी आपात्रयन्तु सिद्धानि चिक्लितवसमे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्राहिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रायाकर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्याहिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दासोऽस्मन् विज्ञेयं पुरुषाणां यः सुधिप्रयतो भूत्वा धूयादाजुमन्वां सूक्तं पञ्चदशकामस्ततं जपेत् हिरण्यवर्णां हरणीं सुवर्णलस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्देयं कामस्वं पुरुषाणः अश्वपूर्वामृतमध्याम् अस्तिनाद प्रमोदिनीं श्रियं देवीमुपभये श्रीमादेवी जुषतां कांसोस्मितां हिरण्यप्राकारां मातां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां ताम्रे आदित्यवर्णे तपसो धियातो वनस्पतिस्तववृक्षोदविल्वः तस्य फलानि तपसा ददन्तो मायान्तरायश्च बाह्यालक्ष्मीः उपैतु मां देवसखा कीर्तिश्चामणिनाशः राजुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेत्यं ददातु मे श्रुतिपाशामलज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतयकमृत्युं च सर्वान्यतुमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं मनसा काममाकृतिं वाचा सत्यमसीमहे पशूनां रूपमन्यस्य मयि श्रेष्ठदामिता कर्तमेन प्रजाभूता मयि सम्भवकर्तवा श्रियं वासे मे कुले मातरं पद्ममालिनीं आपाश्रयन्तु सिक्तानि चिक्लीवसमे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यष्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासस्वन् विन्देयं पुरुषाणः यः शुचिप्रयतो भूत्वा धूयादाज्यमन्वः सूक्तं पञ्चदशं च श्रीकामः सतं जपेत् हिरण्यवर्णां हरणीं सुवर्णरसस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विधेयं रामस्वं पुरुषाणाम् अश्वपूर्वामृतमध्याम् अस्तिनाद प्रमोदिनीं श्रियं देवीमुपभये श्रीमादेवी जुषतां कांसोस्मितां हिरण्यप्राकारां मातरं ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सुधां ताम्रेणे आदित्यवर्णे तपसो धियातो वनस्पतिस्तवरिक्षोदविल्वः तस्य फलानि तपसा गृह्णन्तु मायान्तरायश्च बाह्यालक्ष्मीः उपैतु मां देवसखा कीर्तिश्चामन्यासा राजुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेत्यं ददातु मे
शुक्तिवासामलादेशामलक्ष्मीनास्याम्यहम् अवधिमते समर्दिजावर्णमेघ्रात् गन्धद्वारां दुरादस्यां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामिहोपवेश्यां मनसा काममाकोतिं वाचा सत्यमतीमयि पशूनां रूपमन्यस्य मयि श्रेष्ठेतामिषः कर्तमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासे मे कुले मातरं पद्मालिनीम् आपादयन्तु सिद्धानि चित्रेश्वसमेघ्रे निजदेवीं मातरं श्रियं वासे मे कुले आद्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावा आद्रायकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदो महावा तामावाजातवेदो लक्ष्मीमन्वगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणां यासुचित्रेतो भूत्वा जुयादाज्यमन्वां सूक्तं पञ्चदशवर्षं च श्रीकामस्ततं जपेत् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यविन्देयं गामस्वं पुरुषानहम् अश्वपूर्वामदमध्यमस्तिनाथप्रमोदिनीं श्रियं देवीमपवये श्रीमादेवी दुसरां कामसोऽस्मितां हिरण्यप्राकारां मातां दुरन्ते वृत्तां तर्पयन्ते परमेशां पद्मवर्णां ताम्योपवये श्रियं चन्द्राप्रभासां यशसां दुरन्ते श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण स्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिः सवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायस्य बाह्या लक्ष्मी उभयतमां देवसखः कीर्तिश्च मणिनाशा प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेत्यं ददातु मे श्रुतिभासामलं ज्येष्ठां लक्ष्मीनाशयाम्यहम् अबोधिमनवृद्धिं च सर्वाण्ये तदवेदया गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषणे ईश्वरीं सर्वभूतानां ताम्योपवये श्रिया मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीसंगामः कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासे मे कुले मातरं पद्ममालिने आपासयन्तु सिद्धानि चिक्ले तस्मेघ्रे निजदेवे मातरं श्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिने चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिने सूर्यामिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्यस्वान् विन्देयं पुरुषानः यासुते प्रेतो भूत्वा जुयादाज्यमन्वः सूक्तं पञ्चदशर्थं च श्रीकामस्ततं जपेत् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमन्वगामिनीं यस्यामिरण्यं श्रियं गामस्वं पुरुषाणाम् अश्वपूर्वामदमध्यामस्तिनाथप्रमोदिनीं श्रियं देवीमुपवये श्रीमादेवी दुसरां कामसोऽस्मितां हिरण्यप्राकारां मातरं दुरन्तीं तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां ताम्योपवये श्रियं चन्द्राप्रभासां निजलाजलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सदां तामिने आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायश्च बाह्या लक्ष्मीं उभयतमां देवसखा कीर्तिश्च मणिनाशा प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेत्यं ददातु मे शुक्तिमासामलादेशामलक्ष्मीं नाशयाम्यहम् अवोधिमसिद्धिं च सर्वामिर्णुमेघ्रात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषणे ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठेतामिषः कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनी आभासयन्तु स्निग्धानि चिक्लिश्वसमेघ्रे निजदेवीं मातरं श्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रायकर्णीं यष्टिं सुवर्णां हेममालिनी सूर्यामिरण्मयीं लक्ष्मीं जातवेदो महावः तामादातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणां यासुते प्रेतो भूत्वा जुयादाज्यमन्वां सूक्तं पञ्चदशवर्षं श्रीकामस्ततं जपेत्
ॐ हिरण्यवर्णामरणीं सुवर्णरत्नस्रजां चन्द्रामिरण्मयी लक्ष्मीं जातवेदो महावः कामावः जातवेदो लक्ष्मीमनभगामिनीं तस्यां विरण्यविन्देयं कामस्त्वं पुरुषाणः आसपुरवामृतमद्यां हस्तिनाथप्रमोदिनीं श्रियं देवीमुपब्बये श्रीमादेवी दुसां काम सोस्मितां हिरण्यप्राकारां मातां जगते तीर्थां तर्पयन्ति पर्वेष्ठां पद्मवर्णां काम्योपब्बये श्रियं चन्द्रां प्रभासां यस्ताजलन्ते श्रियं लोके देवदुष्टावतारा तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसान्तन्तो मायान्तरायश्च बाह्यालक्ष्मे उभय त्वमां देव सखः कीर्तिश्च मयिनासः राजभूतस्मिनाष्टेऽस्मिन् प्रीतिमृद्धिं ददातु मे शक्तिवासामलं ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिवसमृद्धिं च सर्वाणि तदमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशने ईश्वरीं सर्वभूतानां तामेवोपब्बये श्रियं मनसा काममाकोतिं वाचा सत्यमसीमहे वसोनां रूपमन्यस्य मयि श्रेष्ठयामिष कर्तमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासे मे कुले मातरं पद्मालिनी आपसयन्तु दिग्धाने चिक्लेत्र समे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आदां पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रामिरण्मयी लक्ष्मीं जातवेदो महावः आदां यत्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्मयी लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमन्भगामिनीं यस्यामिरण्यप्रभूतं गावोदस्वस्मान्विन्देयं पुरुषानः यासुजे प्रेतो पुत्रा जुहुयादाश्च मन्वः सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णामणिं सुवर्णरत्नत्रयां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्भगामिनीं यस्यामिरण्यविन्देयं गामस्वं पुरुषाणः अश्वपूर्वामृतमद्यां हस्तिनाथप्रमोदिनीं श्रियं देवीमुपब्बये श्रीमादेवी सुतां कां सोऽस्मितामिरण्यप्राकारां मातरां जलन्तीं तीर्थां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेवोपब्बये श्रियं चन्द्राप्रभासां सदाजलन्तीं श्रियं लोके देवदुष्टावतारा तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सतां कामृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्समृक्षोदबिल्वः तस्य फलानि तपसा जलन्तो मायान्तरायश्च बाह्यालक्ष्मीं उपैतु मां देव सखा कीर्तिश्च मयिनासः प्रादुर्भूतस्मिराष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे शक्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमतिवृद्धिं च सर्वं मृदु मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्ये ईश्वरीं सर्वभूतानां तामेवोपब्बये श्रियं मनसा काममापूर्तिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतामिष कर्तमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासे मे कुले मातरं पद्ममालिनीं आकाशयन्तु सिद्धानि चिक्लितवसमे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आदां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः आजान्यकर्णीं लक्ष्मीं सुवर्णां हेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्भगामिनीं यस्यामिरण्यप्रभूतं गावोदास्यस्वं विन्देयं पुरुषाणां यासुजे प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् ॐ हिरण्यवर्णामरणीं सुवर्णरत्नत्रयां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यविन्देयं गामस्वं पुरुषाणः अश्वपूर्वामृतमद्यां हस्तिनाथप्रमोदिनीं श्रियं देवीमुपब्बये श्रीमादेवी सुतां कां सोऽस्मितां हिरण्यप्राकारां मातरं जलन्ते तीर्थां तर्पयन्ते पद्मेष्ठां पद्मवर्णां तामेवोपब्बये श्रियं चन्द्रां प्रभासां यस्ताजलन्तीं यं लोके देवदुष्टावतारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा जलन्तो मायान्तरायश्च बाह्यालक्ष्मे
वैतमां देवसखा कीर्तिश्चा मणिनाशः प्रादुर्भूतस्य राष्ट्रेऽस्मिन् ददातु मे स्वस्तिवासामलां देशां लक्ष्मीं नाशयाम्यः अभूतिमदर्जं च सर्वाणि तदयेभ्यः गन्धद्वारां दुरादर्शां नित्यपुष्टां करेतने ईश्वरेण सर्वभूतानां तामियोपवेश्य मनसा काममापूर्तिं वाचा सत्यमसेमहे पशूनां रूपमन्यश्च मयि श्रेयकामयः कर्दमेन तदा भूता मयि सर्वकर्दमा धियमास मे कुले मातरं पद्मालिने आपासयन्तु निष्कामे चिक्लेशसमेवे निजदेवे मातरं श्रियंवासने कुले आदां पुष्करणे पुष्टिं पिङ्गलां पद्मालिने चन्द्रां हिरण्मये लक्ष्मीं जातवेदो महावः आदां यकर्णे लक्ष्मीं सुवर्णां हेममालिने सूर्यां हिरण्मये लक्ष्मीं जातवेदो महावः कामनावः जातवेदो लक्ष्मीमल्पगामिने यस्यां हिरण्यप्रभूतं गावो दास्वस्वान् विन्देयं पुरुषानः यस्ते प्रेतो भूता जुयादाज्यमन्वः सूक्तं पञ्चदशं च श्रीकामस्तुतं जपेत् ॐ हिरण्यवर्णामरणीं स्वर्णऋतुग्रां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमल्पगामिनीं यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानः अष्टपूर्वामृतमध्यामस्तिनाथप्रमोदिनीं श्रियं देवीं मुमुग्भये श्रीमां देवी सुतां कांसोऽस्मितां हिरण्यप्राकारां नादां ग्रन्थिं दीप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभयेष्यां चन्द्रां प्रभासां विसुताचलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीमेन सुतां तामिरणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिश्ववृक्षोतविद्वः तस्य फलानि तपसा गृह्णन्तु मायाञ्जरायश्च बाह्या लक्ष्मीः उभयतु मां देवसखा कीर्तिश्चा मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेत्यं ददातु मे शक्तिपादामलक्ष्मीं नाशयाम्यः अभूतिमस्मृतिं च सर्वाणि त्वमेघा गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणे ईश्वरेण सर्वभूतानां तामियोपवेश्य मनसा काममापूर्तिं वाचा सत्यमसेमहि पशूनां रूपमन्यस्य मयि श्रेयसेतामित कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीं आपासयन्तु सिद्धानि चिक्लित्वास्मे गहे निजदेवीं मातरं श्रियं वासे मे कुले आद्रां पुष्करणे पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रायाः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमल्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देयः पुरुषानः यस्ते प्रतो भूत्वा जुयादाचमन्वः सूक्तं पञ्चदशं च श्रीकामस्तुतं जपेत् ॐ हिरण्यवर्णामरणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमल्पगामिनीं यस्यां हिरण्यविन्देयं कामस्त्वं पुरुषानः अष्टपूर्वामृतमध्यामस्तिनाथप्रमोदिनीं श्रियं देवीमुपभये श्रीमादेवी सुतां कांसोऽस्मितां हिरण्यप्राकारां मातां दुरन्तीं दुरितां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपभये श्रियं चन्द्रां प्रभासां यशसा दुरन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतविद्वः तस्य फलानि तपसा गृह्णन्तु मायान्तरायश्च बाह्या लक्ष्मीः उभयतमां देवसखा कीर्तिश्चा मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेत्यं ददातु मे शक्तिपादामलां देशां लक्ष्मीं नाशयाम्यः अभूतिमसमृद्धिं च सर्वाणि तदमेघ्यः गन्धद्वारां दुरादर्शां नित्यपुष्टां करेक्षणे ईश्वरेण सर्वभूतानां तामियोपवेश्य मनसा काममापूर्तिं वाचा सत्यमसेमहे पशूनां रूपमन्यस्य मयि श्रेयसेतामितः कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीं आपासयन्तु सिद्धानि चिक्लेशवसमे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आदां पुष्करणे पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आदां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः
ताम आवा जातवेदो लक्ष्मीमनपगामिनी यस्यामिरण्यं नभूतं गावो दास्यस्वान् विन्देयं पुरुषाणः जासते प्रयतो भूत्वा जुयादाज्यमन्वः सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् जय माता दी, जय माँ कामाख्या, जय श्री महाकाल महाराज। ओम श्रीमन महागणाधिपते नमः। ओम उमा महेश्वराभ्यो नमः। ओम शशि पुरंदराभ्यो नमः। ओम वाणी हिरण्यगर्भाभ्यो नमः। ओम लक्ष्मी नारायणाभ्यो नमः। ओम कुल देवताभ्यो नमः। ओम इष्ट देवताभ्यो नमः। ओम ग्राम देवताभ्यो नमः। ओम स्थान देवताभ्यो नमः। ओम स्थापित देवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो तीर्थेभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम सर्वेभ्यो ऋषिभ्यो नमः। ओम सर्वेभ्यो सिद्धाय नमः। ओम नवग्रह देवताभ्यो नमः। ओम वास्तु देवताभ्यो नमः। ओम गुरुभ्यो नमः। ओम मातपितजन कमलेभ्यो नमः। ओम पितृभ्यो नमः। ओम चतुष्षष्टि योगिनी देवेभ्यो नमः। ओम षोडश मातृका देवेभ्यो नमः। ओम सप्तघत मातृका देवेभ्यो नमः। ओम सप्तसागरेभ्यो नमः। ओम सप्तऋषिभ्यो नमः। ओम सप्तनदीभ्यो नमः। ओम छम क्षेत्रपालाय नमः। ओम बम भैरवाय नमः। क्रीम कालिकाय नमः। हम हनुमते नमः। ओम ह्रीम हनुमते रामदूताय नमः। ओम क्लीम कृष्णाय नमः। ओम नमो भगवते वासुदेवाय। ओम नमो नारायणाय। ओम लक्ष्मी नारायणाय। ओम ब्रह्मणे नमः। ओम विष्णवे नमः। ओम महेश्वराय नमः। ओम परमात्मने नमः। ओम रुद्राय नमः। ओम ईश्वराय नमः। ओम उग्रवीरं महाविष्णुं जलंतं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। ओम ह्रीं वज्रनखाय तीक्ष्णोष्ठाय दृष्टायुधाय महासिंहाय हुं फट ह्रीं ह्रीं ओम नमः शिवाय ह्रीं ओम ओम श्रीं ह्रीं क्लीं ब्रह्म महाराजाय नमः। ओम ऋषिभ्यो नमः। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ओम काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी च नमस्ता च विद्या दुमा तथा बगला सिद्ध विद्या च मातंगी कमलात्मिका एतदस् महाविद्या सिद्ध विद्या प्रतिर्गिता। ओम श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमो नमः। ओम ऐं क्लीं सौं जगत प्रस्युत्ये नमः। ओम ऐं क्लीं सौं जगत प्रस्युत्ये नमः। ओम ऐं क्लीं सौं जगत प्रस्युत्ये नमः। श्रीं ह्रीं क्लीं ऐं सौं ओम ह्रीं कैल ह्रीं हस्कल ह्रीं सकल ह्रीं सौं ऐं क्लीं ह्रीं श्रीं